इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। श्रीमोदिना अद्य वाराणस्याः उमरहायां नवनिर्मितस्य स्वरवेदमहामन्दिरस्य उद्घाटनं कृतम्। जनैः स्वीयजीवने नवधा व्यवहारान् व्यवहर्तुम् आग्रहं च कृतवान्। अस्य वर्षस्य दूरसञ्चारविधेयकम् अद्य लोकसभायां प्रस्तावितः। भारतीय ऋतुविज्ञानविभागेन तमिलनाडुराज्यस्य विदुरनगरे मदुरै थेनी चेत्यादिषु जनपदेषु प्रचण्डवृष्ट्याः सञ्चेतना ख्यापिता। विश्वबैंक इत्यस्य नवीनतमं प्रवास विकास प्रतिवेदनानुसारं भारतं 2023 वर्षे 25,100 अरब डॉलर रूप्यकैः समं प्रेषितधनस्य बृहत्तमग्राहकत्वेन स्वस्थानं यथावदेव भजते। इस्राएल देशस्य विदेशमन्त्रालयेन ख्यापितं यत् इस्राएल सर्वकारेण रुवेन अजरं भारते नवराजदूतरूपेण नियुक्तेः अनुमोदनं कृतम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् विकसितभारतस्य कृते महिलानां, यूनां, कृषकाणां, निर्धनानां च विकासः अपेक्षते। सर्वकारः विकसितभारतसङ्कल्पयात्रायाः माध्यमेन प्रत्येकलाभार्थिनः कल्याणकारी योजनानां लाभप्रदानाय यथासम्भवं प्रयासरतः अस्ति। तेन अद्य स्वीय संसदीय क्षेत्रे वाराणस्यां 20,000 कोटिरूप्यकात्मिकां 37 विकास परियोजनानां शुभारम्भं कुर्वता उक्तम्। अस्मिन् अवसरे जनसभां सम्बोधयता प्रधानमन्त्रिणा उक्तं यत् विकसित भारत संकल्प यात्रा देशस्य 100 यावत् ग्रामेषु नगरेषु च सम्प्राप्तवती। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् स्वतन्त्रतायाः दशकानन्तरं सम्प्रति देशस्य आध्यात्मिक स्थलानां विकासैः सममेव आर्थिक विकासस्य नूतन कीर्तिमानाः अपि निर्मीयन्ते। श्रीमोदिना अद्य वाराणस्याः उमरहायां नवनिर्मितस्य स्वरवेद महामन्दिरस्य उद्घाटनानन्तरम् उक्तं यत् अयोध्यायां राममन्दिरस्य निर्माणकार्यम् अपि शीघ्रमेव सम्पन्नं भविष्यति। प्रधानमन्त्री उत्तरप्रदेशे स्वीय संसदीय क्षेत्रस्य 2 दिवसीय यात्रायां वर्तते। महामन्दिरस्य भक्तानां सम्बोधयता श्रीमोदिना उक्तं जनैः स्वीय जीवने नवधा व्यवहारान् व्यवहर्तुम् आग्रहं च कृतवान्। एतेषु जलसंरक्षणं, डिजिटल भुक्तानं, संवर्धनं, स्वच्छता, लोकल फॉर वोकल, देशस्य विभिन्न स्थलानां यात्रा, प्राकृतिक कृषि कार्यं, बाजरा इति खाद्यान्नस्य संवर्धनं, स्वास्थ्य संवर्धनं, निर्धनानां सहयोगं च सम्मिलिताः सन्ति। सुन्दर कलाकृतिभिर्युक्तं सपादशतं यावत् कमलदलस्य मन्दिरशिखरं 20,000 जनानां क्षमतायाः 7 तल यावत् मन्दिरमपि एकं प्रतिष्ठितं ध्यानकेन्द्ररूपेण भविष्यति। मन्दिरस्य निर्माण प्रायः 20 वर्षात् प्रचलति। महामन्दिरं 3,00,000 वर्ग फीटमित्यावत् विस्तृतं वर्तते। अस्य भित्तेः उपरि मकराना संगमरमर पाषाणे उत्कीर्णं स्वरवेदस्य 37,300 यावत् श्लोकाः उत्कीर्णाः सन्ति। स्वरवेदः एकः आध्यात्मिक ग्रन्थः वर्तते यस्य लेखनं सद्गुरु श्री सदाफलदेव जी महाराज इत्यनेन कृतमस्ति। यः एकः योगी विहंगम योगस्य संस्थापकः चापि वर्तते। अस्य वर्षस्य दूरसञ्चारविधेयकम् अद्य लोकसभायां प्रस्तावितम्। विधेयकस्य उद्देश्यं दूरसञ्चारसेवानां, दूरसञ्चारजालस्य विकासेन, विस्तारेण, सञ्चालनेन च सम्बन्धितनियमेषु संशोधनं समेकितं कर्तुं च अस्ति। विधेयकमिदं दूरसञ्चारसाधनानां, दूरसञ्चारजालस्य, दूरसञ्चारसेवानां च मानकानां कृते अनुरूपमूल्याङ्कनाय च एका रूपरेखा प्रददाति। राष्ट्रिय सुरक्षा, जन आपत्काल, सार्वजनिक सुरक्षा, उपभोक्तॄणां रक्षणं चेत्यादयः प्रावधानाः अपि वर्तन्ते। सञ्चारमन्त्री अश्विनी वैष्णवः सदने विधेयकमिदं प्रस्तुतवान्। भारतीय ऋतुविज्ञानविभागेन तमिलनाडुराज्यस्य कन्याकुमारी, तिरुनावेली, टूटिकोरिन, तेनकासी, विरदुनगरम,
थेनी चेत्यादिषु जनपदेषु आगामि 2 दिनं यावत् प्रचण्डवृष्ट्याः सञ्चेतना ख्यापिता। चेन्नईनगरे ऋतुविज्ञानविभागस्य एकेन अधिकारिणा संसूचिता यत् येलागिरी, कोयम्बतूर, तिरुपुर, डिण्डिगुल चेत्यादिषु क्षेत्रेषु अत्यधिकवृष्ट्याः सम्भावना दरीदृश्यते। विगतेषु 24 होरासु दक्षिणदिशि 4 मण्डलेषु 12 स्थानेषु अत्यधिकवृष्टिः अथ 39 स्थानेषु प्रचण्डवृष्टिः जायते, येन रेल मार्ग परिवहन सेवाश्च प्रभाविताः जाता, सामान्यजनजीवनमपि बाधितं जातम्। रक्षामन्त्रालयेन उक्तं यत् दिल्ल्याः छावनी स्थितस्य सैन्यचिकित्सालये चिकित्सकाः भारते प्रथमं वारं दुर्लभ प्राथमिक इम्यून डिफिशियेन्सी प्रतिरक्षा अभाव इत्यनेन विकृत रोगेण प्रभावितस्य बालकस्य कृते जीवन रक्षकम् अस्थिमज्जा प्रत्यारोपणं सफलतया कृतवन्तः। मन्त्रालयेन उक्तं यत् अभूतपूर्व प्रक्रियया माध्यमेन समस्यानां सम्मुखीकुर्वता बालकस्य परिवारस्य च जनानां कृते आशायाः नूतनद्वारं समुद्घाटितम्। अद्य नवीदिल्लीनगरे प्रचलतः भारत अन्ताराष्ट्रिय विज्ञान महोत्सवस्य भागरूपेण वैज्ञानिक औद्योगिक अनुसन्धान परिषदे एकः प्रसारकार्यक्रमः आयोजितः। कार्यक्रमे प्रवदन् राष्ट्रिय विज्ञान केन्द्रस्य क्यूरेटर डॉक्टर राज मल्होत्रा अवदत् यत् देशस्य भविष्यं वैज्ञानिक चिन्तनम् अधिकृत्य ये युवः सन्ति तेषाम् उपरि निर्भरं भविष्यति। सः अवदत् यत् भारतीय संविधाने वैज्ञानिक स्वभावः इति शब्दः वर्तते यः अद्वितीयः मन्यते। तेन इदमपि प्रोक्तं यत् जनान् मुक्तमत्या अधिगमनस्य आवश्यकता वर्तते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विश्व बैंक इत्यस्य नवीनतमं प्रवास विकास प्रतिवेदनानुसारं भारतं 2023 वर्षे 25,100 अरब डॉलर रूप्यकैः समं प्रेषित धनस्य बृहत्तम ग्राहकत्वेन स्वस्थानं यथावदेव भजते। दक्षिण एशिया क्षेत्रेषु भारते प्रेषण धनस्य प्रवाहे उल्लेखनीय वृद्धिः अभवत्, येन समग्र सकारात्मक प्रवृत्तौ योगदानं प्रदत्तम्। समग्र रूपेण दक्षिणेशियायां 2023 वर्षे धनानां प्रेषणे 7.2% वृद्धिः अभवत्। इदं प्रतिवेदनं शीर्ष प्रेषण प्राप्त कर्तृत्वेन महत्वपूर्ण स्थानं प्रकाशयति, अपि च प्रेषण परिदृश्ये गतिशीलतां प्रति ध्यानम् आकर्षयति। इस्राएल देशस्य विदेश मन्त्रालयेन ख्यापितं यत् इस्राएल सर्वकारेण रुवेन अजरं भारते नव राजदूतरूपेण नियुक्तेः अनुमोदनं कृतम्। सः नवदिल्ल्यां कदा पदभारं ग्रहीष्यति तस्य सञ्चेतना नागता। सम्प्रति सः रोमेनियायाम् इस्राएल राजदूतरूपेण कार्यरतः अस्ति। श्री अजरः भारते स्थित्वैव श्रीलङ्का भूटान देशयोः अपि राजदूतरूपेण कार्यं विधास्यति। गतरात्रौ क्रिकेट प्रतिस्पर्धायां जोहान्सबर्गस्य न्यू वंडरर्स इत्यत्र त्रिस्पर्धात्मिकीय श्रृंखलायाः प्रथमायां प्रतिस्पर्धायां दक्षिणाफ्रिका दलेन 27 क्षेपचक्रेषु 17 धावनाङ्कानां लक्ष्यं भारतस्य सम्मुखे संस्थापितम्। तस्य च प्रत्युत्तरे भारतदलेन 16 क्षेपचक्रेषु लक्ष्यं सम्प्राप्य दक्षिणाफ्रिका दलम् 8 स्तोभैः पराजितम्। श्रृंखलायाः द्वितीय स्पर्धा श्वः गेबोरा क्षेत्रस्य सेंट जॉर्ज पार्क इत्यस्मिन् क्रीडाङ्गणे भविष्यति। इति वार्ताः।